श्री गुरुभ्यो नमः। महाभाष्यं पस्पशानिहिकस्य द्वितीयकक्ष्या। इतः पूर्वं लौकिकानां वैदिकानां च इति के लौकिकाः शब्दाः के वैदिकाः शब्दाः इति उक्तम्। वैदिकाः खल्वपि इति चतुर्भ्यः अपि वेदेभ्यः तत्र प्रतीकत्वेन चत्वारि वाक्यानि न चत्वारः वाक्यैकदेशाः उदाहृताः। एवञ्च तादृश उदाहरणेन अस्माभिः किम् अवगतं, लौकिकशब्दानां स्वराः न सन्ति, वैदिकशब्दानां स्वराः अवश्यं सन्ति। वस्तुतः लौकिकशब्दानामपि स्वराः सन्ति, परन्तु इदानीम् अस्माभिः नाद्रियते तावदेव। अतः लौकिकशब्दानां विषये तावत् लौकिकशब्दानां विषये स्वराः नाद्रियन्ते, वैदिकशब्दानां विषये स्वराः अवश्यम् आद्रियन्ते इति भेदः। लौकिकशब्दाः पदरूपाः उपलभ्यन्ते, वैदिकशब्दाः तावत् वाक्यरूपाः एव उपलभ्यन्ते। तत्र लौकिकशब्दानां विषये पदानाम् आनुपूर्वी एवमेव स्यात् इति नियमः नास्ति, वैदिकशब्दानां विषये पदानाम् आनुपूर्वी एवमेव स्यात् इति भवतु। एवं कथनेन किं ज्ञायते, अत्र व्याकरणे एतद् अनयोः उभयोः अपि व्याख्यानम् अनुशासनम् उपलभ्यते। तत्र सूत्रं यदि सामान्यं विद्यते, सूत्रे विशेषनिर्देशः यदि नास्ति, तर्हि सः विधिः लोकवेद उभयसाधारणः इति अस्माभिः अवगन्तव्यम्। भाषायाम् इति यदि वदेत्, तर्हि तत्सूत्रप्रतिपादितः विधिः केवलं लोके। भाषा नाम लौकिकशब्दः, भाष्यते इति भाषा। भाषा नाम प्रयोज्य प्रयोजकवृद्धयोः मध्ये यः व्यवहारः, सः व्यवहारः भाषा इत्युच्यते। भाष्यते इति भाषा। एवञ्च तत्र यथा कथञ्चित् पदानां परिणामः भवति, विपरिणामः भवति, अनुपूर्व्यां विपरिणामः भवति। एवं रीत्या लौकिकानां शब्दानां वैदिकानाम् इति तत्र यदि कश्चन विधिः वेदे एव इति अभिप्रैति आचार्यः, तर्हि छन्दसि इति वदेत्। यदि उभयत्र, तर्हि तत् निर्दिशेत्, सर्वत्र इत्यादि रूपेण सः निर्दिशेत्। एवञ्च इदं व्याकरणं लोकवेद उभयसाधारणम् इति इतरव्याकरणेभ्यः अस्य वैशिष्ट्यं विद्यते इति ज्ञेयं। तदर्थमेव भगवान् भाष्यकारः एतदुक्तवान्। इतः परम् एवञ्च ये शब्दाः के एतेषां शब्दानाम् अनुशासनम् अत्र उपलभ्यते इति ज्ञातम्। तदनन्तरं शब्दः नाम कः इति संशयः। इत्युक्ते इदानीं लौकिकशब्दान् आदाय सः वदति, गौरश्वः पुरुषः इति उक्तं किल, तत्र प्रथमं गौः इति शब्दः प्रयुक्तः। लोकव्यवहारे अपि गौः इति शब्दः प्रयुज्यते। इदानीं चतुष्पात् जन्तुः कश्चन चरति, तदानीं प्रयोजकः तं जन्तुम् उद्दिश्य निर्दिश्य गौः इति वदति। अयं गौः अथवा इयं गौः इति वदति अन्यं प्रति। अयं गौः शुक्लः इति वदति। अयं गौः चेष्टते इति वदति। तद्वत् अस्मिन् गवि गोत्वमस्ति इति निर्दिशति। तत्र पश्यतु, चतुष्पात् जन्तुः विद्यते, जन्तुम् आदाय तादृशजन्तुविषये गौः इति शब्दः प्रयुज्यते। तस्मिन् व्यवहारे गौः इति ध्वनिः अपि अस्ति। सः जन्तुः तावत् इत्युक्ते द्रव्यरूपः सः पशुः, सः जन्तुः अपि विद्यते। तत्र शुक्लादिगुणाः अपि सन्ति। यदा वा रोमाञ्चः जायते तस्य गोः, तदानीं रोमाञ्चक्रिया अस्ति। सः जन्तुः इतस्ततः चरति, तदानीं क्रिया अस्ति। तस्मिन् गवि यः धर्मः विद्यते, स एव धर्मः अन्यत्रापि दृश्यते गवि। एवञ्च तस्मिन् तत्र
गवि गोत्वं विद्यते, एवं बहु विद्यते, एकस्मिन्नेव व्यवहारे एते सर्वेपि सन्ति। पृच्छति अस्मिन् व्यवहारे इत्युक्ते गौः इत्युक्ते यादृशज्ञानम् अस्माकं बुद्धौ जायते तस्मिन् ज्ञाने बहवः पदार्थाः सन्ति। इदानीं गौः इति वदति, अस्माकं बुद्धौ तावत् गोरूपपदार्थस्य कस्यचित् चतुष्पाद जन्तोः अवभासः भवति। तदानीम् अस्माकं बुद्धौ गौः इति शब्दः अपि विषयः भवति, शब्दमपि वयं जानीमः। तदानीं तत्र गोद्रव्यमपि विषयः भवति, शुक्लादिगुणाः अपि विषयाः भवन्ति, तत्र रोमाञ्च इतस्ततश्चरणादि क्रियाः अपि विषयाः भवन्ति। पशुः इत्युक्ते पशुः चलन् अस्ति किल, तादृशप्रतीतिः भवति बुद्धौ। किञ्च गोत्वादिज्ञानं भवति, एवं बहु भवति। एतेषां बहूनां मध्ये शब्दः इति कः उच्यते इति पृच्छति। अथ गौः इत्यत्र गौः इति व्यवहारे कः शब्दः? शब्दः इति वैयाकरणैः कः उच्यते? तदनन्तरं पृच्छति यत्तत् सास्ना लाङ्गूल ककुद खुर विषाणि अर्थरूपं सः शब्दः। इदानीं यत् तत् सास्ना लाङ्गूल ककुद खुर विषाणि यत् तत् अर्थरूपं सः शब्दः इति पृच्छति। इदानीं गौः इत्युक्ते बुद्धौ कश्चन अर्थः भासते। कीदृश अर्थः इत्युक्ते तस्मिन् अर्थे सास्ना अपि अस्ति, सास्ना विशिष्टः अर्थः, लाङ्गूल विशिष्टः अर्थः, ककुद विशिष्टः अर्थः, विषाण विशिष्टः अर्थः। सास्ना लाङ्गूल ककुद खुर विषाणि खुर विशिष्टः। एतत् सर्वं सास्ना इत्युक्ते गोः गलकम्बलम् इति वदामः, गलस्थाने कम्बलवत् कश्चन अवयवः अस्ति, तस्य किं नाम? सास्ना इति नाम। लाङ्गूलम् इत्युक्ते पश्चाद्भागे यत् लम्बमानम् अस्ति तस्य लाङ्गूलमिति नाम। सास्ना लाङ्गूल। ककुदम् इत्युक्ते तस्य ग्रीवायाः उपरि भागे उन्नतः कश्चन प्रदेशः, सः ककुदम् इति उच्यते। तदनन्तरं खुरम् इत्युक्ते गोः पादस्थाने तत्र भेदद्वयं भागद्वयं विद्यते, तस्य अधः विद्यमानस्य भागस्य खुरम् इति नाम। विषाणम् इत्युक्ते शृङ्गम्। एतत् सर्वम् एतादृश अवयवविशिष्टः कश्चन अर्थः बुद्धौ भासते। एवञ्च एतादृश अवयवविशिष्टः यः पदार्थः स एव शब्दः इति उच्यते वा? गौः इत्युक्ते गौः इत्यत्र गौः इति व्यवहारे कः शब्दः? स एव शब्दः वा? एतादृशस्य बुद्धौ अवभासमानस्य एव शब्दः इति नाम किं? बुद्धौ वा भवतु बहिः वा भवतु, यत्तत् सास्ना लाङ्गूल ककुद खुर विषाण्यर्थरूपं सः शब्दः न इत्याह। न तत् न द्रव्यं नाम तत्। अस्य किं नाम? द्रव्यम् इति नाम। गुणवत्वं क्रियावत्वं वा द्रव्यसामान्यलक्षणम् इति विद्यते किल। अतः सास्ना लाङ्गूल ककुद खुर विषाण्यर्थरूपं यत् तत् कथं विद्यते? द्रव्यरूपं विद्यते। अतः तस्य शब्दः इति व्यवहारः तद्विषये नास्ति। शब्दशब्दवाच्यः सः न, सः तावत् द्रव्यशब्दवाच्यः न तु शब्दशब्दवाच्यः। द्रव्य इति शब्दस्य वाच्यः न तु शब्दः इति शब्दस्य वाच्यः। पुनः यत्तत् इंगितं चेष्टितं निमिषितं सः शब्दः। गौः इत्युक्ते बहिः विद्यमानः पशुः वा भवतु, बुद्धौ भासमानः पशुः वा भवतु, सः किं करोति इत्युक्ते तस्य शरीरे रोमाञ्चः भवति। ईषत् शरीरे यदि स्पन्दः तर्हि तस्य इंगितम् इति नाम। शरीरे तत्र वैवर्ण्यं भवेत्, रोमाञ्चः भवेत्, अस्य सर्वस्य व्यवहारस्य अस्य सर्वस्य कर्मणः इंगितम् इति नाम। एवञ्च इंगितं पश्यामः।
चेष्टितं पश्यामः इतस्ततः वालचालनं करोति अतः अथवा इतस्ततः बहिः इत्युक्ते सूक्ष्मरूपः व्यापारः इंगितमिति अतीव स्थूलरूपः व्यापारः चेष्टितम् इति स्वीकर्तुं शक्नुमः। तत् चेष्टितं निमिषितम् इत्युक्ते अक्षिस्पन्दनं करोति सः पशुः। अस्य सर्वस्य मिलित्वा शब्दः इति नाम किम्? एवञ्च तस्मिन् पशौ किं किं विद्यते? इंगितं विद्यते, निमिषितं विद्यते, चेष्टितं विद्यते। एतत् सर्वं शब्दः इति उच्यते वा? शब्दशब्दस्य वाच्यार्थः एतत् सर्वं वा इति पृच्छति। यत् तर्हि यत् इंगितं निमिषितं चेष्टितं तत् सः शब्दः। प्रथमं तावत् शब्दानाम् अनुशासनम् इति उक्तं किल? सः शब्दः तत्र विद्यमान शब्दशब्दस्य अर्थः किम् एतत् इति पृच्छति। यत् तर्हि तद् इंगितं निमिषितं चेष्टितं तत् सः शब्दः। शब्दानुशासनम् इत्यत्र विद्यमान शब्दशब्दस्य अर्थः किम् अयं? न इत्याह न क्रिया नाम सा, तस्याः क्रिया इति नाम। इंगितं वा भवतु, निमिषितं वा भवतु, इंगितं वा भवतु, चेष्टितं वा भवतु, निमिषितं वा भवतु, एतत् सर्वं क्रिया इति उच्यते। तर्हि शब्दशब्दस्य एवञ्च इंगित निमिषित चेष्टितादयः क्रियाशब्दवाच्याः न तु शब्दशब्दवाच्याः इति जातं भवतु। यत्तर्हि तत् शुक्लः नीलः कपिलः कपोतः इति सः शब्दः। तस्मिन् जन्तौ तस्मिन् पशौ कश्चन वर्णः अस्ति, शुक्लवर्णः। अन्यत्र पशौ तावत् कृष्णः इति वर्णः, अन्यत्र कपिलः इति वर्णः, अन्यत्र पशौ तावत् कपोतः इति एवं रीत्या वर्णाः सन्ति किल, रूपमस्ति किल, रूपविशेषाः। एते एव शब्दशब्दवाच्याः वा। किं कारणम् इत्युक्ते गौः इत्युक्ते वर्णरहितः कश्चन पदार्थः, वर्णरहितं किञ्चित् द्रव्यं न भासते। बहिरपि वर्णरहितं किञ्चित् द्रव्यं नास्ति, वर्णेन सहैव विद्यते। यथा वा क्रियया यथा वा सास्ना लाङ्गूल ककुद खुर विषाणादिभिः सह पदार्थः अस्ति, यथा वा इंगित निमिषित चेष्टितादिभिः सह एव सः पदार्थः अस्ति, तथा एव शुक्ल नील कपिल कपोतादि वर्ण सहितः एव सः पदार्थः तद् द्रव्यमस्ति। एवञ्च एतेषां शब्दः इति नाम वा। यतः गौः इत्युक्ते एतेषामपि प्रतीतिः भवति, एतेपि सन्ति, एतेषामपि बुद्धौ अवभासः भवति। तर्हि एते शब्दाः वा। यत् शुक्लः नीलः कपिलः कपोतः इति तत् सः शब्दः। नेत्याः गुणो नाम सः न गुणः सः इत्युक्ते शुक्लः नीलः कपिलः कपोतः इति अयं सर्वोपि गुणः इत्युक्ते गुणशब्दवाच्याः एते, न तु शब्दशब्दवाच्याः। गुणो नाम सः। यत्तर्हि भिन्नेषु अभिन्नं छिन्नेषु अच्छिन्नं सामान्यभूतं सः शब्दः। इदानीं गौः इति वदामः, तत् द्रव्यमस्ति, तस्मिन् गोत्वमस्ति। एवञ्च यदा गौः इति वदामः बुद्धौ वा कश्चन पदार्थः भासते, तदानीं गोत्वम् इति एकः धर्मः विद्यते किल, तं त्यक्त्वा सः पदार्थः नावभासते। तं धर्मं त्यक्त्वा जातिं तां त्यक्त्वा सः तत् द्रव्यं नोपलभ्यते। तर्हि जातिः एव शब्दशब्देन उच्यते वा? किं जातिः किं रूपा इत्युक्ते भिन्नेषु अभिन्नं। 100 गावः सन्ति, सर्वत्र गोषु किम् अस्ति इत्युक्ते पृथक् पृथक् गोत्वमस्ति। यद्यपि तत्र गावः भिन्नभिन्नाः, तथापि गोत्वम् अभिन्नमेव विद्यते। भिन्नेषु अभिन्नं, छिन्नेषु अच्छिन्नम्। इदानीम् एकः गौः अथवा एका गौः मृता इत्युक्ते छिन्ना नाम मृता, तथापि गोत्वं तावत् अच्छिन्नं, गोत्वं न म्रियते, गोत्वं तथैव अस्ति।
एवञ्च गोत्वं कथमस्ति भिन्नेषु गोषु अभिन्नं विद्यते तत्र छिन्नेषु छिन्ने गवि अपि गविच्छिन्ने अपि अथवा गविच्छिन्नायाम् अपि अच्छिन्नं विद्यते गोत्वं तादृशगोत्वमेव शब्दः किं कारणं यदा गौः इति वदामः तदानीं गोत्वस्यापि प्रतीतिः भवति अतः पृच्छति तर्हि यत् भिन्नेषु अभिन्नं छिन्नेषु अच्छिन्नं सामान्यभूतं तत् सः शब्दः नेत्याः आकृतिर्नाम सा अस्य सामान्यस्य किं नाम आकृतिः अस्माकं शास्त्रे इदानीम् आकृतिः अन्या जातिः अन्या इति कुत्रचित् व्यवहारः कुत्रचित् तावत् जातिः एव आकृतिशब्देन अपि उच्यते एवञ्च सामान्यम् इति यत् उच्यते स एव अर्थः जातिः इति स एव अर्थः आकृतिः इत्येव अत्रापि उच्यते न इत्याह आकृतिर्नाम सा एवञ्च छिन्नेषु अच्छिन्नं भिन्नेषु अभिन्नं सामान्यभूतं गोत्वम् इति यत् विद्यते तस्य कः वाचकः इत्युक्ते आकृतिः आकृतिशब्दस्य अर्थः एव गोत्वादि जातयः एवञ्च शब्दशब्दवाच्याः न एते अपि तु आकृतिशब्दवाच्याः एव एते तर्हि पश्यन्तु गौः इति व्यवहारः तस्मिन् व्यवहारे एते सर्वेपि सन्ति तस्मिन् व्यवहारे यदा वा गौः इति एकः शब्दः व्यवह्रियते तदानीं तस्मिन् व्यवहारे द्रव्यमपि अन्तर्भूतं विद्यते तस्मिन् व्यवहारे गुणाः अपि अन्तर्भूताः सन्ति तस्मिन् व्यवहारे क्रिया अपि अन्तर्भूता अस्ति तस्मिन् व्यवहारे जातिः अपि अन्तर्भूता अस्ति तथापि एते सर्वे न शब्दाः तस्मिन् व्यवहारे ध्वनिः अपि अन्तर्भूतः अस्ति ध्वनिः नाम नादः ध्वनिः इति सामान्यतया वयं वक्तुं शक्नुमः इत्युक्ते अस्माकं श्रवणस्य श्रोत्रस्य विषयः यः अस्ति अस्माकं श्रोत्रेन्द्रियेण यः कश्चन विषयः तावत् गृह्यते ज्ञायते तस्य एव ध्वनिः इति नाम इदानीं शब्दः इति वदामः किल सः प्रायः अस्माकं लोकव्यवहारे ध्वनिः एव शब्दः इत्युच्यते इदानीं मम श्रोत्रेन्द्रियं कञ्चन विषयं गृह्णाति गृहीत्वा मम कीदृशं ज्ञानं भवति अस्मात् यन्त्रात् नादः आगच्छति ध्वनिः आगच्छति नादः इत्यपि मास्तु ध्वनिः आगच्छति इति ज्ञानम् अस्ति स एवञ्च स एव श्रोत्रविषयः अस्ति श्रोत्रविषयीभूतस्य तस्य एव ध्वनिः इति नाम प्रायः लोके ध्वनिः एव शब्दः इत्युच्यते परन्तु अस्मिन् प्रकरणे पक्षद्वयम् अस्ति अत्र प्रथमं तावत् मुख्यः पक्षः कः इत्युक्ते ध्वनेः शब्दः इति नाम नास्ति ध्वनिभिन्नः अन्यः कश्चन अस्ति तस्य एव किं नाम शब्दः इति नाम इति प्रतिपादयति एवञ्च श्रोत्रविषयीभूतः यः ध्वनिः सः शब्दः इति लोके प्रायः सर्वैः व्यवह्रियते परन्तु वैयाकरणानां मतानुरोधेन श्रोत्रविषयीभूतस्य ध्वनेः शब्दः इति नाम न तद्भिन्नः कश्चन एव शब्दः इत्युच्यते इति इतः परं प्रतिपादयति अवतारिकात्वेन अहम् उक्तवान् कस्तर्हि शब्दः एवञ्च यदा शब्दस्य यस्मिन् व्यवहारे शब्दः अस्ति तस्मिन् व्यवहारे यद्यपि एते सर्वेपि सन्ति तथापि एतेषां शब्दशब्दवाच्यत्वं नास्ति एते सर्वेपि द्रव्यं गुणः कर्म सामान्यम् इत्येवं रीत्या एते उच्यन्ते कस्तर्हि शब्दः येन उच्चारितेन सास्ना लाङ्गूल ककुद खुर विषाणीनां सम्प्रत्ययः भवति सः शब्दः अयम् अभिप्रायः वस्तुतः शब्दः कः इति स्पष्टं वक्तुम् अहं न प्रभवामि तथापि एवम् अहं वदामि किमिति चेत् इदानीं सास्ना लाङ्गूल ककुद खुर विषाण्यर्थरूपं
किञ्चित् विद्यते किल किं तथा उक्तं द्रव्यमिति शुक्ल नील पीत इत्यादि गुणाः सन्ति किल ते इंगित निमिषित चेष्टितादयः सन्ति किल क्रियाः ताः छिन्नेषु अच्छिन्न भिन्नेषु अभिन्न इति केते इत्युक्ते जातिः इति पश्यन्तु तत्र अस्माकं ज्ञाने द्रव्यं वा भवतु तद्वत् गुणाः वा भवन्तु अथवा गुणः वा भवतु क्रिया वा भवतु सामान्यं जातिः वा भवतु एतत् सर्वम् अस्माकं ज्ञाने विषयाः भवन्ति किल तादृश विषयीभवनं प्रति केन एते सर्वेपि अस्माकं बुद्धौ विषयाः भवन्ति स एव शब्दः येन इत्युक्ते येन उच्चारितेन येन सास्ना लाङ्गूल ककुद खुर विषाणिनां सम्प्रत्ययः भवति द्रव्यविषयकज्ञानं प्रकृते द्रव्यं किं सास्ना लाङ्गूल ककुद खुर विषाण्यर्थरूप द्रव्य विषाण्यर्थरूप गो इत्येवं रूप द्रव्यज्ञानं तद्वत् शुक्ल नीलादि गुणाख्य गुणज्ञानं तद्वत् इंगित निमिषित चेष्टितादि रूप क्रियाज्ञानं छिन्ने गोत्व विषयक ज्ञानम् एतादृश ज्ञानं येन भवति स एव शब्दः इति वक्तव्यम् येन उच्चारितेन इति अनन्तरं भवतु येन सास्ना लाङ्गूल ककुद खुर विषाणिनां सम्प्रत्ययः ज्ञानं भवति स एव शब्दः केन भवति चिन्तयामः केन इत्युक्ते ध्वनिः गौः इति एकः शब्दः अस्ति गौः इत्युक्ते अनेन शब्दः इत्युक्ते ध्वनिः शब्दः इति मास्तु गौः इति एकः ध्वनिः अस्ति तेन ध्वनिना एव एतत् सर्वं तावत् ज्ञायते गौः इत्युक्ते एव सास्नालाङ्गूलादि मद् द्रव्यविषयकज्ञानं भवति गौः इत्युक्ते एव शुक्लः गौः इति शुक्लादि गुणविशिष्टज्ञानं भवति गौः इत्युक्ते एव रोमाञ्चादिविशिष्ट गोज्ञानं भवति गौः इत्युक्ते एव तत्र गोत्वविशिष्ट गोज्ञानं भवति एवञ्च गौः इति ध्वनिना एव एतादृशज्ञानं भवति एतादृशज्ञानम् इत्युक्ते एतादृश सकलविषयकज्ञानं भवति इति कारणात् गौः इति ध्वनिः एव शब्दः इति स्वीकर्तव्यं वा इत्युक्ते न किञ्चित् चिन्तनं कुरु गौः इत्यत्र कति अवयवाः सन्ति गकार औकार विसर्गाः सन्ति तर्हि एते त्रयः ध्वनयः गकारध्वनिः औकारध्वनिः विसर्गध्वनिः एते ध्वनयः पृथक् पृथक् एतादृश अर्थबोधं जनयन्ति वा अथवा मिलित्वा अर्थबोधं जनयन्ति वा पृथक् पृथक् अर्थबोधं जनयन्ति इति यदि स्वीकुर्मः तदानीम् अपि दोषः मिलित्वा अर्थबोधं कुर्वन्ति अर्थबोधं जनयन्ति इति तत्रापि दोषः कः दोषः गौः इत्यत्र केवलं गकारः एतादृशज्ञानं जनयति इत्युक्ते तर्हि गौः इत्यत्र गकारः एव पर्याप्तः गकारेणैव अलम् औकारः मास्तु विसर्गः मास्तु ग इत्युक्ते एव एतेषां सर्वेषां ज्ञानं भवेत् अथवा औ इत्युक्ते एव एतेषां सर्वेषां ज्ञानं भवेत् द्रव्यगुण कर्म सामान्यादीनां ज्ञानं भवति अथवा विसर्गेणैव ज्ञानं भवति तर्हि एक एव वर्णः पृथक् पृथक् अर्थबोधं जनयति वर्णः इत्युक्ते दोषः मिलित्वा एते वर्णबोधं जनयन्ति इत्युक्ते तत्र मेलनमेव न भवति गकार औकार विसर्गाणां मेलनं विद्यते किल मेलनं न भवति किं कारणम् इत्युक्ते प्रथमक्षणे गकारः उत्पद्यते तस्मिन् क्षणे औकारः नास्ति विसर्गोऽपि नास्ति यदा यस्मिन् क्षणे औकारः उत्पद्यते तदानीं गकारः नष्टः विसर्गः न उत्पन्नः यस्मिन् क्षणे विसर्गः उत्पद्यते तदानीं गकारोऽपि नष्टः औकारोऽपि नष्टः एवञ्च एते सर्वेपि वर्णाः एतेषां मेलनं न भवति तर्हि एते मिलित्वा अर्थबोधं जनयन्ति इति सोऽपि वादः न घटते
तर्हि किं ज्ञायते अन्यः कश्चन इदानीं ध्वनयः एव अर्थबोधकाः इति सर्वेपि चिन्तयन्ति सर्वो लोकः चिन्तयति परन्तु एतस्य ध्वनेः तावत् अर्थबोधकत्वं न सम्भवति इति कारणात् अन्यः कश्चन विद्यते स एव येन केनचित् सास्नालाङ्गूलककुदखुरविषाणिनां सम्प्रत्ययः भवति सः शब्दः सः कः एवञ्च इदानीं गौः इति यदा ध्वनिः उच्चार्यते गौः इति ध्वनिः यदा वा मम श्रोत्रेण गृह्यते तदनन्तरमेव किल ज्ञानं भवति अन्यः कश्चन ज्ञानम् उत्पादयति इत्युक्ते कोऽपि न श्रूयते किल इति प्रश्नः भवति अतः वदति भाष्यकारः येन उच्चारितेन इत्युक्ते सः अन्यः कश्चन अस्माभिः स्वीकृतः किल सः उच्चारितः इत्युक्ते यदा तावत् ध्वनयः मुखात् उत्पद्यन्ते यदा वा ध्वनिः गृह्यते अस्माकं श्रोत्रेण तदनन्तरं तावत् सः व्यक्ती भवति एवञ्च येन उच्चारितेन येन उच्चरितवर्णैः अभिव्यक्तेन येन गौः इत्युक्ते गकारः उच्चार्यते औकारः अपि उच्चार्यते विसर्गोऽपि उच्चार्यते एतेषाम् उच्चारण अनन्तरम् अन्यः कश्चन व्यक्तः अभिव्यक्तः भवति तेन एव सास्नालाङ्गूल ककुदखुरविषाणि न केवलं विषाणि शुक्लनीलादिगुणविशिष्टस्य इंगितनिमिषदेष्टिदादिक्रियाविशिष्टस्य गोत्वविशिष्टस्य कस्यचित् पदार्थस्य ज्ञानं भवति अतः स एव शब्दः एवञ्च किं जातम् इदानीं लोके द्रव्यमपि न शब्दः गुणः अपि न शब्दः तत्र गोरूपद्रव्यं गौः अपि न शब्दः किं कारणं तस्य द्रव्यत्वात् गोत्वमपि न शब्दः तस्य जातिरूपत्वात् शुक्लः इति सोऽपि न शब्दः तस्य गुणरूपत्वात् रोमाञ्चः न शब्दः तस्य क्रियारूपत्वात् अथवा ध्वनिः विद्यते किल सः शब्दः वा न सः तदतिरिक्तः अन्यः कश्चन एव शब्दः भवितुमर्हति इति परमसिद्धान्तः येन उच्चारितेन सास्नालाङ्गूल ककुदखुरविषाणिनां सम्प्रत्ययः भवति सः शब्दः परन्तु यदि स एव स्फोटः इति उच्यते सः एकः एव इति सिद्धान्तः सः नित्यः इति सिद्धान्तः यदा वा वयं मुखतः वर्णानाम् अथवा पदादीनाम् उच्चारणं कुर्मः तदानीमेव सः अभिव्यक्तः भवति अभिव्यक्तः एव स्फोटः अर्थबोधं जनयति नित्यः यः स्फोटः अनभिव्यक्तः विद्यते सः अर्थबोधं न जनयति इति अस्माकं सिद्धान्तः पदम् इति वदामः वाक्यम् इति वदामः एतत् सर्वं किम् आदाय इत्युक्ते स्फोटं मनसि निधाय एव पदं वाक्यम् इत्यादि व्यवहाराः इति सिद्धान्तः परन्तु स्फोटविषये अनुशासनं न चलति अतः द्वितीयपक्षः ननु लोके यः ध्वनिः विद्यते सोऽपि शब्दः भवतु इति द्वितीयपक्षम् अवतारयति अथवा प्रतीतपदार्थकः लोके ध्वनिः शब्दः इत्युच्यते ध्वनिः एव शब्दः सः ध्वनिः कथं विद्यते प्रतीतपदार्थकः इत्युक्ते पदार्थप्रतीतिः जाता प्रतीतः पदार्थः इत्युक्ते गौः इत्यत्र सास्नालाङ्गूलादिपदार्थविषयकज्ञानं भवति तादृश अर्थेन सहितः कः गौः इति ध्वनिः एवञ्च प्रतीतपदार्थकः ध्वनिः शब्दः इति लोके उच्यते तस्य उदाहरणं ब्रूते शब्दं कुरु इति वदति शब्दं कुरु इत्यत्र स्फोटः न क्रियते अपितु ध्वनिः एव क्रियते मा शब्दं कार्षीः इत्युक्ते ध्वनिं मा कुरु इत्यर्थः शब्दकारी अयं मानकः इत्युक्ते ध्वनिं करोति इति ध्वनिं कुर्वन् एवम् उच्यते यः मानवकः ध्वनिं कुर्वन् अस्ति सः मानवकः एवम् उच्यते तस्मात् ध्वनिः शब्दः इति द्वितीयः पक्षः अतः शब्दानुशासनम् इत्यत्र व्यवहारे तावत् ध्वनयः एव शब्दशब्दत्वेन उच्यन्ते परमसिद्धान्ते तावत् स्फोटः एव इति एतावता समापयति श्रीगुरुभ्यो नमः।